नामधेयस्य कौशलगोत्रोद्भवस्य रामकृष्णनामधेयस्य कल्याणनामधेयस्य भरद्वाजगोत्रोद्भवस्य कृष्णमुक्तनामधेयस्य विजयलक्ष्मीनामधेयस्य पृथ्वीराजनामधेयस्य शशाङ्कनामधेयस्य काश्मीरगोत्रोद्भवस्य कृष्णानरामस्य वेङ्कटनागकृष्णस्य वेङ्कटनागकृष्णनिखिलामधेयस्य कामकानुष्ठानगोत्रस्य गिरिशर्मामधेयस्य वेङ्कटनागलक्ष्मणामधेयस्य नागमणिकार्तिकेयनामधेयस्य गोत्रोद्भवस्य नागमल्लेश्वरामधेयस्य धनलक्ष्मीनामधेयस्य अंशनामधेयस्य ऐश्वर्यनामधेयस्य अविनाशनामधेयस्य मार्कण्डेयगोत्रोद्भवस्य सुधाकरनामधेयस्य जगन्नामधेयस्य वैजटगोत्रोद्भवस्य रेवतनामधेयस्य अमितानन्दस्य आराध्यनामधेयस्य भरद्वाजगोत्रोद्भवस्य शिवरामभक्तांशादस्य आदिलक्ष्मी कामेश्वरी रोहिणक्षयादस्य कवितानामधेयस्य अर्थांशादस्य उस्मुनीलगोत्रोद्भवस्य राजरेड्डिनामधेयस्य सरितानामधेयस्य देवनामधेयस्य दिव्यानामधेयस्य माट्लगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य अर्चनानामधेयस्य सीतानामधेयस्य गौरीनामधेयस्य वरुणनामधेयस्य चक्रगोत्रोद्भवस्य सन्तोषकुमारनामधेयस्य भवनानामधेयस्य पिण्डिकुलगोत्रोद्भवस्य आलय चंद्रमोहनामधेयस्य रूपाकुमारनामधेयस्य रवीन्द्रकुमारनामधेयस्य राधिकानामधेयस्य अपूर्वशीनामधेयस्य गणेश हरिचंद्रनामधेयस्य किशोरकुमारनामधेयस्य लक्ष्मीदीपिकानामधेयस्य कुशलनामधेयस्य श्रीमयनामधेयस्य दीपकुमारनामधेयस्य राधिकानामधेयस्य सिद्धार्थनामधेयस्य सुनिजानामधेयस्य सुशिवतस्य वेंकटेशनामधेयस्य चंद्रग्रहनामधेयस्य राजेशनामधेयस्य सुरेशनामधेयस्य राकेशनामधेयस्य मत्स्यगोत्रोद्भवस्य विश्वनाथ जयशंकरनामधेयस्य विजयनामधेयस्य वेंकटविशेषनामधेयस्य श्रीगुणामधेयस्य भानुविनायकनामधेयस्य मेघेश्वरनामधेयस्य मोदिकानामधेयस्य सुगोत्रोद्भवस्य रामसदामधेयस्य गीतानामधेयस्य भगवतनामधेयस्य सुतानामधेयस्य कार्तिकेयनामधेयस्य कल्याणनामधेयस्य गजगोत्रोद्भवस्य विष्णुमुद्रामधेयस्य नागमणिनामधेयस्य श्रावणनामधेयस्य दीपिकानामधेयस्य नागरत्नामधेयस्य शिवकुमारनामधेयस्य वसुनीलगोत्रोद्भवस्य रामनामधेयस्य सुमतानामधेयस्य अर्जिकानामधेयस्य विशालानामधेयस्य चंद्रशेखरनामधेयस्य गीतानामधेयस्य वत्सनामधेयस्य श्रीवर्षनामधेयस्य श्रावणकुमारनामधेयस्य कवितानामधेयस्य वसुनीनामधेयस्य रामादेवगोत्रस्य वेंकटाचलनामधेयस्य सीतानामधेयस्य हर्षिकानामधेयस्य अर्जुनामधेयस्य कोटिगोत्रस्य वैभवनामधेयस्य लक्ष्मीमनोहरनामधेयस्य नचिकेतनामधेयस्य गौरीगोत्रस्य अश्वत्थसिद्धिनामधेयस्य श्रीराजकार्तिकेयनामधेयस्य वसुमूर्गोत्रस्य श्रीनिवासनामधेयस्य मूलानामधेयस्य प्रशान्तनामधेयस्य निखिलनामधेयस्य शान्तनामधेयस्य चन्द्रश्रीरामधेयस्य वृष्टिगोत्रस्य विश्वनाथ सत्यनारायणस्य बालगुणामधेयस्य सुदेहासननामधेयस्य गम्भीरगोत्रस्य वेंकटेशनामधेयस्य सीतानामधेयस्य मनशिवानामधेयस्य नितिजुट्टनामधेयस्य गौरीगोत्रस्य गुरुमूर्तनामधेयस्य भारतीयनामधेयस्य रामानामधेयस्य ब्रह्मशिवोत्रस्य रामेश्वरनामधेयस्य वेंकटेशनामधेयस्य साईकृष्णनामधेयस्य मंगलशिवोत्रस्य सूर्यपद्मनामधेयस्य सत्यप्रकाशनामधेयस्य नागलक्ष्मणामधेयस्य प्रवणनामधेयस्य अंशात्मनामधेयस्य भरद्वाजगोत्रस्य सूर्यप्रकाशनामधेयस्य माधवीनामधेयस्य कार्तिकेयनामधेयस्य भरद्वाजगोत्रस्य साईप्रकाशनामधेयस्य मंदिरानामधेयस्य मंगलशिवोत्रस्य विष्णुनामधेयस्य अनिकरानामधेयस्य श्रवणगोत्रस्य महालक्ष्मी मणिकण्ठस्वामिनामधेयस्य भरद्वाजगोत्रस्य देशिमधर्मनामस्य अनिलक्ष्मणामधेयस्य विष्णुगोत्रस्य बोम्बलिवेणुनामधेयस्य देवधर्मामधेयस्य प्रकाशनामधेयस्य ललितानामधेयस्य गौतमवंशगोत्रस्य कांतिलाल पटेल पुष्पावेल पटेल शशि पटेलनामधेयस्य पूनमवेल पटेलनामधेयस्य उत्कलनामधेयस्य काशीनामधेयस्य दिवालनामधेयस्य पुलिबालगोत्रस्य श्यामनामधेयस्य उमामहेशनामधेयस्य नामधेयस्य कनिष्कनामधेयस्य जमीगोत्रस्य नरसिंहनामधेयस्य रघुकुलनामधेयस्य श्री हरिप्रसादनामधेयस्य रंगलक्ष्मणामधेयस्य श्रावणी मोहनमुनिनामधेयस्य कृष्णदीप्तिनामधेयस्य केन्द्रनामधेयस्य भानुनामधेयस्य भरद्वाजगोत्रस्य उपनीलगोत्रस्य पुरुषोत्तरनामधेयस्य सुकन्यानामधेयस्य सुन्दरनामधेयस्य दीप्तानामधेयस्य अनेकनामधेयस्य रोहिणक्षत्रस्य तृषानामधेयस्य अनुराधानामक्षत्रस्य वामदेव ब्रह्मर्षिगोत्रस्य वेंकटाचार्य नागपुण्यावधीनामधेयस्य आसितनामधेयस्य नागकुमारीनामधेयस्य पतिलगोत्रस्य नागराजनामधेयस्य मणिकुमारनामधेयस्य सुगोत्रस्य श्रीनिवासनामधेयस्य दुर्गागणेशकरनामधेयस्य दारवंशिगोत्रस्य धनलक्ष्मी दिव्यानामधेयस्य मूलकुलगोत्रस्य मल्लिकार्जुनामधेयस्य राजकनामधेयस्य उमामहेशनामधेयस्य दीप्तानामधेयस्य वैद्यनामधेयस्य गिरीशकुमारनामधेयस्य कैडिबालगोत्रस्य सुंदररेड्डिनामधेयस्य भक्तनामधेयस्य दीपरेड्डिनामधेयस्य सिंधुनामधेयस्य कौशिकगोत्रस्य रामाराव सरस्वतीनामधेयस्य पवनकृष्ण गीतानामधेयस्य महतीनामधेयस्य प्रणतीनामधेयस्य गडग्लगोत्रस्य दयाकरनामधेयस्य मुतारामधेयस्य रमागोत्रस्य लक्ष्मी हंसनामधेयस्य चरंद्रेजनामधेयस्य गौंडगोत्रस्य पाशमहेन्द्रगोत्रनामधेयस्य शिवांशगोत्रमहातेजस्वीनामधेयस्य ऋषिकेश दत्तनामधेयस्य घोड़ागोत्रस्य गोवर्धन चंद्रनामधेयस्य शाम्बी साम्य साई सजयनामधेयस्य भरतगोत्रस्य रामदेवनामस्य भूमिगोत्रस्य जगदीश भक्तवतानामधेयस्य साईधरनामस्य शिखानामस्य शैलजानामस्य जीवोत्रस्य यामिनी कृष्णा रत्नावतीनामधेयस्य शामजीवोत्रस्य रामप्रसादनामस्य मंजुलानामस्य लक्ष्मी नृसिंहनामधेयस्य गौतम
गोत्रस्य राघव अनिलकुमार सिंजेट्ल गोत्रस्य रमेश श्रीवाणी विशालाक्षी मौर्य नामधेयस्य कौर्णी गोत्रस्य रवि नामधेयस्य सुनीता नामधेयस्य भव्यतेज नामधेयस्य हेमांस्य गोत्र ओम कालिंच गजानन भगवान की जय। ओम दधे दधे काम राजन विष्णु स्वस्य वाजनः सर्वे नामकार गणाय नमो विदाय भावदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कल्पनाय नमो बलविद्रणाय नमो बलाय नमो बलशंकराय नमो सर्वभूताय नमः दक्षिणास्त्रमयामि ओम नमः सर्वे सर्वे शंकराय नमः शरणाय नमः शिवाय च शिवधराय च शुक्रमदेवी आर्जन शुक्रमसेजोतिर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 से
आज्येन स्थापयामि। ओम घरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते सर्वेभ्यः स्थापयामि। ओम तादृशवसुविद्यानिर्मणे स्वादनन्दाय सर्वेदानाय सर्ववर्णाय वायुभ्यः तत्पुरुषाय हे महादेवाय हे गणोत्रप्रचोदयात्। ओम शास्त्रभ्यां सर्वभूतानां ब्रह्मा शिवो देव प्रोत्साह करने से प्रकार पूरे श्रीलंका